श्रीसुब्रह्मण्यकरावलम्बस्तोत्रं हे स्वामिनादकरुणाकरदीनबन्धो श्रीपार्वतीसमुखपङ्कजपद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा मम देहि करावलम्बं देवादिदेवनुतदेवगणादिनाद देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपादा देवर्षि नारदमुनीन्द्रसुगीतकीर्ते वल्ली सनादमम देहि नित्यान्नदाननिरता तस्मात्प्रदानपरिपूरितभक्तकामा श्रुत्यागमप्रणववाच्य निजस्वरूपा वल्ली सनादमम देहि करावलम्बम् त्रौञ्चा सुरेन्द्रपरिकण्डनशक्तिशूल पासादिशस्त्रपरिमण्डितदिव्यपाणि श्रीकुण्डलीसद्रुततुण्डसिखीन्द्रवाः वल्ली सनादमदेहे करावलम्बं देवादिदेवरथमण्डलमद्य वेद्या दृडचापहस्तं दृढचापहस्तम् सूरं निहत्य सुरकोटिभिरीड्यमान देहि करावलम्बम् हारादिरत्नमणियुक्तकिरीटहारा केयूरकुण्डललसत्वचाभिराम हे वीरतारकजयामरवृन्दवन्द्या वल्लीसनादमम देहि करावलम्बम् पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयैः पञ्चामृतैः प्रमुदितेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरियुक्तपरासनाद वल्ली मम देहि करावलम्बं श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं भक्त्वा तु मामवकलादरकान्तिकान्त्या वल्ली सनाद मम देहि करावलम्बम् ृति सुब्रह्मण्यः करावलम्बं पुण्यं ये पठन्ति द्विजोत्तमा ते सर्वे मुक्तिमायान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यः करावलम्बमिदं प्रातरुत्तायः पठेत् कोटिजन्मकृतं पापं तत्क्षणादेवनस्यति